नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः
नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च
मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः
नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः
नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः
नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जीवां पातु जगन्नाथः कण्ठं मे विमलो रविः
नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः नासां मे द्वादशात्मा च मुखं मे मित्रनन्दनः जिह्वां पातु जगन्नाथः कण्ठं मे विमलो रविः।